अथातो बस्तिविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। वातोल्बणेषु दोषेषु वाते वाबस्तिरिष्यते। उपक्रमाणां सर्वेषां सोग्रणीस्त्रिविधस्तु सः। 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 निरूहोन्वासनं वस्तिः उत्तरस्तेन साधयेत्। गुल्मानाः खुडप्लीह शुद्धातिसारशूलिनः। निरूहोन्वासनं वस्तिरुत्तरस्तेन साधयेत्। गुल्मानाः खुडप्लीह शुद्धातिसारशूलिनः। निरूहोन्वासनं वस्तिरुत्तरस्तेन साधयेत्। गुल्मानाः खुडप्लीह शुद्धातिसारशूलिनः। निरूहोन्वासनं वस्तिरुत्तरस्तेन साधयेत्। गुल्मानाः खुडप्लीह शुद्धातिसारशूलिनः। जीर्णज्वरप्रतिश्याय शुक्रानिलमलग्रहान् वर्ध्माश्मरीरजोनाशान् दारुणांश्चानिलामयान्। जीर्णज्वरप्रतिश्याय शुक्रानिलमलग्रहान् वर्ध्माश्मरीरजोनाशान् दारुणांश्चानिलामयान्। जीर्णज्वरप्रतिश्याय शुक्रानिलमलग्रहान् वर्ध्माश्मरीरजोनाशान् दारुणांश्चानिलामयान्। जीर्णज्वरप्रतिश्याय शुक्रानिलमलग्रहान् वर्ध्माश्मरीरजोनाशान् दारुणांश्चानिलामयान्। अनास्थाप्यास्त्वतिस्निग्धः शतोरस्को भृशं कृशः। आमातिसारीवमिमान् संशुद्धो दत्तनावनः। अनास्थाप्यास्त्वतिस्निग्धः क्षतोरस्को भृशं कृशः। अनास्थाप्यास्त्वतिस्निग्धः क्षतोरस्को भृशं कृशः। आमातिसारीवमिमान् संशुद्धो दत्तनावनः। अनास्थाप्यास्त्वतिस्निग्धः क्षतोरस्को भृशं कृशः। आमातिसारीवमिमान् संशुद्धो दत्तनावनः। अनास्थाप्यास्त्वतिस्निग्धः क्षतोरस्को भृशं कृशः। आमातिसारीवमिमान् संशुद्धो दत्तनावनः। श्वासकाशप्रसेकार्षो हिद्माद्मानाल्पवह्नयः। शूनपायुः कृताहारः बद्धच्छिद्रोदकोदरी। श्वासकाशप्रसेकार्षो हिद्माद्मानाल्पवह्नयः।
शूनपायुः कृताहारो बद्धच्छिद्रोदकोदरी शूनपायुः कृताहारो बद्धच्छिद्रोदकोदरी श्वासकाशप्रसेकार्शो हिध्माध्मानाल्पवह्नयः शूनपायुः कृताहारो बद्धच्छिद्रोदकोदरी श्वासकाशप्रसेकार्शो हिध्माध्मानाल्पवह्नयः शूनपायुः कृताहारो बद्धच्छिद्रोदकोदरी कुष्ठी च मधुमेही च कुष्ठी च मधुमेही च मासान् 7 च गर्भिणी मासान् 7 च गर्भिणी आस्थाप्या एव चान्वास्याः आस्थाप्या एव चान्वास्याः विशेषादतिवह्नयः विशेषादतिवह्नयः कुष्ठी च मधुमेही च मासान् 7 च गर्भिणी कुष्ठी च मधुमेही च मासान् 7 च गर्भिणी आस्थाप्या एव चान्वास्या विशेषादतिवह्नयः आस्थाप्या एव चान्वास्या विशेषादतिवह्नयः कुष्ठी च मधुमेही च मासान् 7 च गर्भिणी आस्थाप्या एव चान्वास्या विशेषादतिवह्नयः कुष्ठी च मधुमेही च मासान् 7 च गर्भिणी आस्थाप्या एव चान्वास्या विशेषादतिवह्नयः रूक्षाः केवलवातार्ताः रूक्षाः केवलवातार्ताः नानुवास्यास्त एव च नानुवास्यास्त एव च रूक्षाः केवलवातार्ता नानुवास्यास्त एव च रूक्षाः केवलवातार्ता नानुवास्यास्त एव च येनास्थाप्यास्तथा पाण्डु येनास्थाप्यास्तथा पाण्डु कामलामेह पीनसाः कामलामेह पीनसाः निरन्नप्लीह विड्भेदि निरन्नप्लीह विड्भेदि गुरुकोष्ठकफोदराः गुरुकोष्ठकफोदराः येनास्थाप्यास्तथा पाण्डुकामलामेह पीनसाः येनास्थाप्यास्तथा पाण्डुकामलामेह पीनसाः निरन्नप्लीह विड्भेदि गुरुकोष्ठकफोदराः निरन्नप्लीह विड्भेदि गुरुकोष्ठकफोदराः येनास्थाप्यास्तथा पाण्डुकामलामेह पीनसाः निरन्नप्लीह विड्भेदि गुरुकोष्ठकफोदराः येनास्थाप्यास्तथा पाण्डुकामलामेह पीनसाः निरन्नप्लीह विड्भेदि गुरुकोष्ठकफोदराः अभिष्यन्ति भृशस्थूल अभिष्यन्ति भृशस्थूल कृमिकोष्ठाढ्यमारुताः कृमिकोष्ठाढ्यमारुताः पीते विषे गरे पच्याम् पीते विषे गरे पच्याम् श्लीपदीगलगण्डवान् श्लीपदीगलगण्डवान् अभिष्यन्ति भृशस्थूल कृमिकोष्ठाढ्यमारुताः अभिष्यन्ति भृशस्थूल कृमिकोष्ठाढ्यमारुताः पीते विषे गरे पच्याम् श्लीपदीगलगण्डवान् पीते विषे गरे पच्याम् श्लीपदीगलगण्डवान् अभिष्यन्ति भृशस्थूल कृमिकोष्ठाढ्यमारुताः पीते विषे गरे पच्याम् श्लीपदीगलगण्डवान् अभिष्यन्ति भृशस्थूल कृमिकोष्ठाढ्यमारुताः पीते विषे गरे पच्याम् श्लीपदीगलगण्डवान् तयोस्तु नेत्रम् हेमादि तयोस्तु नेत्रम् हेमादि धातुदार्वस्थिवेणुजम् धातुदार्वस्थिवेणुजम् गोपुच्छाकारमच्छिद्रम् गोपुच्छाकारमच्छिद्रम् श्लक्ष्णर्जुगुलिकामुखम् श्लक्ष्णर्जुगुलिकामुखम् तयोस्तु नेत्रम् हेमादिधातुदार्वस्थिवेणुजम् तयोस्तु नेत्रम् हेमादिधातुदार्वस्थिवेणुजम् गोपुच्छाकारमच्छिद्रम् श्लक्ष्णर्जुगुलिकामुखम् गोपुच्छाकारमच्छिद्रम् श्लक्ष्णर्जुगुलिकामुखम् तयोस्तु नेत्रम् हेमादिधातुदार्वस्थिवेणुजम् गोपुच्छाकारमच्छिद्रम् श्लक्ष्णर्जुगुलिकामुखम्
तयोस्तु नेत्रम् हेमादिधातुदार्वस्थिवेणुजम् गोपुच्छाकारमच्छिद्रम् श्लक्ष्णज्जुगुलिकामुखम् ऊनेब्दे पञ्चपूर्णेऽस्मिन् आसप्तभ्योऽङ्गुलानि षट् सप्तमे सप्ततान्यष्टौ द्वादशे षोडशे नव ऊनेब्दे पञ्चपूर्णेऽस्मिन्नासप्तभ्योऽङ्गुलानि षट् सप्तमे सप्ततान्यष्टौ द्वादशे षोडशे नव ऊनेब्दे पञ्चपूर्णेऽस्मिन्नासप्तभ्योऽङ्गुलानि षट् सप्तमे सप्ततान्यष्टौ द्वादशे षोडशे नव ऊनेब्दे पञ्चपूर्णेऽस्मिन्नासप्तभ्योऽङ्गुलानि षट् सप्तमे सप्ततान्यष्टौ द्वादशे षोडशे नव द्वादशैव परं विंशात् वीक्ष्य वर्षान्तरेषु च वयोबलशरीराणि प्रमाणमभिवर्धयेत् द्वादशैव परं विंशाद्वीक्ष्य वर्षान्तरेषु च वयोबलशरीराणि प्रमाणमभिवर्धयेत् द्वादशैव परं विंशाद्वीक्ष्य वर्षान्तरेषु च वयोबलशरीराणि प्रमाणमभिवर्धयेत् द्वादशैव परं विंशाद्वीक्ष्य वर्षान्तरेषु च वयोबलशरीराणि प्रमाणमभिवर्धयेत् स्वाङ्गुष्ठेन समं मूले स्थौल्येनाग्रे कनिष्ठया पूर्णेऽब्देऽङ्गुलमादाय तदर्धार्धप्रवर्धितम् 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 त्र्यङ्गुलं परमं छिद्रम् मूलेऽग्रे वहते तु यत् मुद्गं माशं कलायं च क्लिन्नं कर्कन्धुकं क्रमात् त्र्यङ्गुलं परमं छिद्रं मूलेऽग्रे वहते तु यत् मुद्गं माशं कलायं च क्लिन्नं कर्कन्धुकं क्रमात् त्र्यङ्गुलं परमं छिद्रं मूलेऽग्रे वहते तु यत् मुद्गं माशं कलायं च क्लिन्नं कर्कन्धुकं क्रमात् त्र्यङ्गुलं परमं छिद्रं मूलेऽग्रे वहते तु यत् मुद्गं माशं कलायं च क्लिन्नं कर्कन्धुकं क्रमात् मूलच्छिद्रप्रमाणेन प्रान्ते घटितकर्णिकम् वर्त्याग्रे पिहितं मूले यथा स्वं द्व्यङ्गुलान्तरम् मूलच्छिद्रप्रमाणेन प्रान्ते घटितकर्णिकम् वर्त्याग्रे पिहितं
मूले यथा स्वं व्यङ्गुलान्तरम् वर्त्याग्रे पिहितं मूले यथा स्वं व्यङ्गुलान्तरम् मूलच्छिद्रप्रमाणेन प्रान्ते घटितकर्णिकम् वर्त्याग्रे पिहितं मूले यथा स्वं व्यङ्गुलान्तरम् मूलच्छिद्रप्रमाणेन प्रान्ते घटितकर्णिकम् वर्त्याग्रे पिहितं मूले यथा स्वं व्यङ्गुलान्तरम् कर्णिकाद्वितयं नेत्रे कर्णिकाद्वितयं नेत्रे कुर्यात् तत्र च योजयेत् कुर्यात् तत्र च योजयेत् कर्णिकाद्वितयं नेत्रे कुर्यात् तत्र च योजयेत् कर्णिकाद्वितयं नेत्रे कुर्यात् तत्र च योजयेत् अजाविमहिषादीनाम् अजाविमहिषादीनाम् बस्तिं सुमृदितं दृढम् बस्तिं सुमृदितं दृढम् कषायरक्तं निश्छिद्र कषायरक्तं निश्छिद्र ग्रन्थिगन्धशिरं तनुम् ग्रन्थिगन्धशिरं तनुम् अजाविमहिषादीनां बस्तिं सुमृदितं दृढम् अजाविमहिषादीनां बस्तिं सुमृदितं दृढम् कषायरक्तं निश्छिद्र ग्रन्थिगन्धशिरं तनुम् कषायरक्तं निश्छिद्र ग्रन्थिगन्धशिरं तनुम् अजाविमहिषादीनां बस्तिं सुमृदितं दृढम् कषायरक्तं निश्छिद्र ग्रन्थिगन्धशिरं तनुम् अजाविमहिषादीनां बस्तिं सुमृदितं दृढम् कषायरक्तं निश्छिद्र ग्रन्थिगन्धशिरं तनुम् ग्रथितं साधुसूत्रेण ग्रथितं साधुसूत्रेण सुखसंस्थाप्य भेषजम् सुखसंस्थाप्य भेषजम् बस्त्यभावेङ्कपादं वा बस्त्यभावेङ्कपादं वा न्यसेद्वासोऽथवा घनम् न्यसेद्वासोऽथवा घनम् ग्रथितं साधुसूत्रेण सुखसंस्थाप्य भेषजम् ग्रथितं साधुसूत्रेण सुखसंस्थाप्य भेषजम् बस्त्यभावेङ्कपादं वा न्यसेद्वासोऽथवा घनम् बस्त्यभावेङ्कपादं वा न्यसेद्वासोऽथवा घनम् ग्रथितं साधुसूत्रेण सुखसंस्थाप्य भेषजम् बस्त्यभावेङ्कपादं वा न्यसेद्वासोऽथवा घनम् ग्रथितं साधुसूत्रेण सुखसंस्थाप्य भेषजम् बस्त्यभावेङ्कपादं वा न्यसेद्वासोऽथवा घनम् निरूहमात्रा प्रथमे निरूहमात्रा प्रथमे प्रकुञ्चो वत्सरे परम् प्रकुञ्चो वत्सरे परम् प्रकुञ्चवृद्धिः प्रत्यब्दम् प्रकुञ्चवृद्धिः प्रत्यब्दम् यावत् षट्प्रसृतास्ततः यावत् षट्प्रसृतास्ततः निरूहमात्रा प्रथमे प्रकुञ्चो वत्सरे परम् निरूहमात्रा प्रथमे प्रकुञ्चो वत्सरे परम् प्रकुञ्चवृद्धिः प्रत्यब्धं यावत् षट्प्रसृतास्ततः प्रकुञ्चवृद्धिः प्रत्यब्दं यावत् षट्प्रसृतास्ततः निरूहमात्रा प्रथमे प्रकुञ्चो वत्सरे परम् प्रकुञ्चवृद्धिः प्रत्यब्दं यावत् षट्प्रसृतास्ततः निरूहमात्रा प्रथमे प्रकुञ्चो वत्सरे परम् प्रकुञ्चवृद्धिः प्रत्यब्दं यावत् षट्प्रसृतास्ततः प्रसृतं वर्धयेदूर्ध्वम् प्रसृतं वर्धयेदूर्ध्वम् द्वादशाष्टादशस्य तु द्वादशाष्टादशस्य तु आसप्ततेरिदं मानम् आसप्ततेरिदं मानम् दशैव प्रसृताः परम् दशैव प्रसृताः परम् प्रसृतं वर्धयेदूर्ध्वं द्वादशाष्टादशस्य तु प्रसृतं वर्धयेदूर्ध्वं द्वादशाष्टादशस्य तु आसप्ततेरिदं मानं दशैव प्रसृताः परम् आसप्ततेरिदं मानं दशैव प्रसृताः परम् प्रसृतं वर्धयेदूर्ध्वं द्वादशाष्टादशस्य तु आसप्ततेरिदं मानं दशैव प्रसृताः परम् प्रसृतं वर्धयेदूर्ध्वं द्वादशाष्टादशस्य तु आसप्ततेरिदं मानं दशैव प्रसृताः परम् यथा यथं निरूहस्य
यथा यथं निरूहस्य पादो मात्रानुवासने पादो मात्रानुवासने आस्थाप्यं स्नेहितं स्विन्नम् आस्थाप्यं स्नेहितं स्विन्नं शुद्धं लब्धबलं पुनः शुद्धं लब्धबलं पुनः यथा यथं निरूहस्य पादो मात्रानुवासने यथा यथं निरूहस्य पादो मात्रानुवासने आस्थाप्यं स्नेहितं स्विन्नं शुद्धं लब्धबलं पुनः आस्थाप्यं स्नेहितं स्विन्नं शुद्धं लब्धबलं पुनः यथा यथं निरूहस्य पादो मात्रानुवासने आस्थाप्यं स्नेहितं स्विन्नं शुद्धं लब्धबलं पुनः यथा यथं निरूहस्य पादो मात्रानुवासने आस्थाप्यं स्नेहितं स्विन्नं शुद्धं लब्धबलं पुनः अन्वासनार्हं विज्ञाय अन्वासनार्हं विज्ञाय पूर्वमेवानुवासयेत् पूर्वमेवानुवासयेत् शीते वसन्ते च दिवा शीते वसन्ते च दिवा रात्रौ केचित्ततोऽन्यदा रात्रौ केचित्ततोऽन्यदा अन्वासनार्हं विज्ञाय पूर्वमेवानुवासयेत् अन्वासनार्हं विज्ञाय पूर्वमेवानुवासयेत् शीते वसन्ते च दिवा रात्रौ केचित्ततोऽन्यदा शीते वसन्ते च दिवा रात्रौ केचित्ततोऽन्यदा अन्वासनार्हं विज्ञाय पूर्वमेवानुवासयेत् शीते वसन्ते च दिवा रात्रौ केचित्ततोऽन्यदा अन्वासनार्हं विज्ञाय पूर्वमेवानुवासयेत् शीते वसन्ते च दिवा रात्रौ केचित्ततोऽन्यदा अभ्यक्तस्नातमुचितात् अभ्यक्तस्नातमुचितात् पादहीनं हितं लघु पादहीनं हितं लघु अस्निग्धरूक्षमशितम् अस्निग्धरूक्षमशितं सानुपानं द्रवादि च सानुपानं द्रवादि च अभ्यक्तस्नातमुचितात् पादहीनं हितं लघु अभ्यक्तस्नातमुचितात् पादहीनं हितं लघु अस्निग्धरूक्षमशितं सानुपानं द्रवादि च अस्निग्धरूक्षमशितं सानुपानं द्रवादि च अभ्यक्तस्नातमुचितात् पादहीनं हितं लघु अस्निग्धरूक्षमशितं सानुपानं द्रवादि च अभ्यक्तस्नातमुचितात् पादहीनं हितं लघु अस्निग्धरूक्षमशितं सानुपानं द्रवादि च कृतचङ्क्रमणं मुक्त कृतचङ्क्रमणं मुक्त विण्मूत्रं शयने सुखे विण्मूत्रं शयने सुखे नात्युच्छ्रितेन चोच्छीर्षेत् नात्युच्छ्रितेन चोच्छीर्षे संविष्टं वामपार्श्वतः संविष्टं वामपार्श्वतः कृतचङ्क्रमणं मुक्तविण्मूत्रं शयने सुखे कृतचङ्क्रमणं मुक्तविण्मूत्रं शयने सुखे नात्युच्छ्रितेन चोच्छीर्षे संविष्टं वामपार्श्वतः नात्युच्छ्रितेन चोच्छीर्षे संविष्टं वामपार्श्वतः कृतचङ्क्रमणं मुक्तविण्मूत्रं शयने सुखे नात्युच्छ्रितेन चोच्छीर्षे संविष्टं वामपार्श्वतः कृतचङ्क्रमणं मुक्तविण्मूत्रं शयने सुखे नात्युच्छ्रितेन चोच्छीर्षे संविष्टं वामपार्श्वतः सङ्कोच्य दक्षिणं सक्थि सङ्कोच्य दक्षिणं सक्थि प्रसार्य च ततो परम् प्रसार्य च ततो परम् सङ्कोच्य दक्षिणं सक्थि प्रसार्य च ततो परम् सङ्कोच्य दक्षिणं सक्थि प्रसार्य च ततो परम् अथास्य नेत्रं प्रणयेत् अथास्य नेत्रं प्रणयेत् स्निग्धे स्निग्धमुखं गुदे स्निग्धे स्निग्धमुखं गुदे उच्छ्वास्य वस्तेर्वदने उच्छ्वास्य वस्तेर्वदने बद्धे हस्तमकम्पयन् बद्धे हस्तमकम्पयन् अथास्य नेत्रं प्रणयेत् स्निग्धे स्निग्धमुखं गुदे
अथास्य नेत्रं प्रणयेत् स्निग्धे स्निग्धमुखं गुदे उच्छ्वास्य बस्तेर्वदने बद्धे हस्तमकम्पयन् उच्छ्वास्य बस्तेर्वदने बद्धे हस्तमकम्पयन् अथास्य नेत्रं प्रणयेत् स्निग्धे स्निग्धमुखं गुदे उच्छ्वास्य बस्तेर्वदने बद्धे हस्तमकम्पयन् अथास्य नेत्रं प्रणयेत् स्निग्धे स्निग्धमुखं गुदे उच्छ्वास्य बस्तेर्वदने बद्धे हस्तमकम्पयन् पृष्ठवंशं प्रति ततः पृष्ठवंशं प्रति ततः नातिद्रुतविलम्बितम् नातिद्रुतविलम्बितम् नातिवेगं न वा मन्दम् नातिवेगं न वा मन्दम् सकृदेव प्रपीडयेत् सकृदेव प्रपीडयेत् पृष्ठवंशं प्रति ततो नातिद्रुतविलम्बितम् पृष्ठवंशं प्रति ततो नातिद्रुतविलम्बितम् नातिवेगं न वा मन्दं सकृदेव प्रपीडयेत् नातिवेगं न वा मन्दं सकृदेव प्रपीडयेत् पृष्ठवंशं प्रति ततो नातिद्रुतविलम्बितम् नातिवेगं न वा मन्दं सकृदेव प्रपीडयेत् पृष्ठवंशं प्रति ततो नातिद्रुतविलम्बितम् नातिवेगं न वा मन्दं सकृदेव प्रपीडयेत् सावशेषं च कुर्वीत सावशेषं च कुर्वीत वायुशेषे हि तिष्ठति वायुशेषे हि तिष्ठति सावशेषं च कुर्वीत वायुशेषे हि तिष्ठति सावशेषं च कुर्वीत वायुशेषे हि तिष्ठति दत्ते तूत्तानदेहस्य दत्ते तूत्तानदेहस्य पाणिना ताडयेत् स्फिजौ पाणिना ताडयेत् स्फिजौ तत्पार्ष्णिभ्यां तथा शय्यां तत्पार्ष्णिभ्यां तथा शय्यां पादतश्च त्रिरुत्क्षिपेत् पादतश्च त्रिरुत्क्षिपेत् दत्ते तूत्तानदेहस्य पाणिना ताडयेत् स्फिजौ दत्ते तूत्तानदेहस्य पाणिना ताडयेत् स्फिजौ तत्पार्ष्णिभ्यां तथा शय्यां पादतश्च त्रिरुत्क्षिपेत् तत्पार्ष्णिभ्यां तथा शय्यां पादतश्च त्रिरुत्क्षिपेत् दत्ते तूत्तानदेहस्य पाणिना ताडयेत् स्फिजौ तत्पार्ष्णिभ्यां तथा शय्यां पादतश्च त्रिरुत्क्षिपेत् दत्ते तूत्तानदेहस्य पाणिना ताडयेत् स्फिजौ तत्पार्ष्णिभ्यां तथा शय्यां पादतश्च त्रिरुत्क्षिपेत् ततः प्रसारिताङ्गस्य सोपधानस्य पार्ष्णिके आहन्यान्मुष्टिनाङ्गं च स्नेहेनाभ्यज्यमर्दयेत् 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 वेदनार्तमिति स्नेहः न हि शीघ्रं निवर्तते योज्यः शीघ्रं निवृत्तेन्यः स्नेहोतिष्ठन्न कार्यकृत् वेदनार्तमिति स्नेहो न हि शीघ्रं निवर्तते योज्यः शीघ्रं निवृत्तेन्यः स्नेहोतिष्ठन्न कार्यकृत्
वेदनार्थमिति स्नेहो न हि शीघ्रं निवर्तते योज्यशीघ्रं निवृत्तेऽन्यस्नेहो तिष्ठन्न कार्यकृत वेदनार्थमिति स्नेहो न हि शीघ्रं निवर्तते योज्यशीघ्रं निवृत्तेऽन्यस्नेहो तिष्ठन्न कार्यकृत दीप्ताग्निं त्वागतस्नेहं दीप्ताग्निं त्वागतस्नेहं सायाह्ने भोजयेल्लघु सायाह्ने भोजयेल्लघु निवृत्तिकालः परमः निवृत्तिकालः परमः त्रयो यामास्ततः परम् त्रयो यामास्ततः परम् दीप्ताग्निं त्वागतस्नेहं सायाह्ने भोजयेल्लघु दीप्ताग्निं त्वागतस्नेहं सायाह्ने भोजयेल्लघु निवृत्तिकालः परमस्त्रयो यामास्ततः परम् निवृत्तिकालः परमस्त्रयो यामास्ततः परम् दीप्ताग्निं त्वागतस्नेहं सायाह्ने भोजयेल्लघु निवृत्तिकालः परमस्त्रयो यामास्ततः परम् दीप्ताग्निं त्वागतस्नेहं सायाह्ने भोजयेल्लघु निवृत्तिकालः परमस्त्रयो यामास्ततः परम् अहोरात्रमुपेक्षेत अहोरात्रमुपेक्षेत परतः फलवर्तिभिः परतः फलवर्तिभिः तीक्ष्णैर्वावस्तिभिः कुर्यात् तीक्ष्णैर्वावस्तिभिः कुर्यात् यत्नं स्नेहनिवृत्तये यत्नं स्नेहनिवृत्तये अहोरात्रमुपेक्षेत परतः फलवर्तिभिः अहोरात्रमुपेक्षेत परतः फलवर्तिभिः तीक्ष्णैर्वावस्तिभिः कुर्याद्यत्नं स्नेहनिवृत्तये तीक्ष्णैर्वावस्तिभिः कुर्याद्यत्नं स्नेहनिवृत्तये अहोरात्रमुपेक्षेत परतः फलवर्तिभिः तीक्ष्णैर्वावस्तिभिः कुर्याद्यत्नं स्नेहनिवृत्तये अहोरात्रमुपेक्षेत परतः फलवर्तिभिः तीक्ष्णैर्वावस्तिभिः कुर्याद्यत्नं स्नेहनिवृत्तये अतिरौक्ष्यादनागच्छन् न चेज्जाड्यादिदोषकृत न चेज्जाड्यादिदोषकृत उपेक्षेतैव हि ततः उपेक्षेतैव हि ततः अध्युषितश्च निशां पिबेत् अध्युषितश्च निशां पिबेत् अतिरौक्ष्यादनागच्छन्न चेज्जाड्यादिदोषकृत अतिरौक्ष्यादनागच्छन्न चेज्जाड्यादिदोषकृत उपेक्षेतैव हि ततोऽध्युषितश्च निशां पिबेत् उपेक्षेतैव हि ततोऽध्युषितश्च निशां पिबेत् अतिरौक्ष्यादनागच्छन्न चेज्जाड्यादिदोषकृत उपेक्षेतैव हि ततोऽध्युषितश्च निशां पिबेत् अतिरौक्ष्यादनागच्छन्न चेज्जाड्यादिदोषकृत उपेक्षेतैव हि ततोऽध्युषितश्च निशां पिबेत् प्रातर्नागरधान्याम्भः प्रातर्नागरधान्याम्भः कोष्णं केवलमेव वा कोष्णं केवलमेव वा अन्वासये तृतीयेऽह्नि अन्वासये तृतीयेऽह्नि पञ्चमे वा पुनश्च तम् पञ्चमे वा पुनश्च तम् प्रातर्नागरधान्याम्भः कोष्णं केवलमेव वा प्रातर्नागरधान्याम्भः कोष्णं केवलमेव वा अन्वासये तृतीयेऽह्नि पञ्चमे वा पुनश्च तम् अन्वासये तृतीयेऽह्नि पञ्चमे वा पुनश्च तम् प्रातर्नागरधान्याम्भः कोष्णं केवलमेव वा अन्वासये तृतीयेऽह्नि पञ्चमे वा पुनश्च तम् प्रातर्नागरधान्याम्भः कोष्णं केवलमेव वा अन्वासये तृतीयेऽह्नि पञ्चमे वा पुनश्च तम् यथा वा स्नेहपक्तिः स्यात् यथा वा स्नेहभक्तिः स्यात् अतोऽत्युल्बणमारुतान्
अतोऽत्युल्बणमारुतान् व्यायामनित्यान् दीप्ताग्नीन् व्यायामनित्यान् दीप्ताग्नीन् रूक्षांश्च प्रतिवासरम् रूक्षांश्च प्रतिवासरम् यथा वा स्नेहभक्तिः स्यादतोऽत्युल्बणमारुतान् यथा वा स्नेहभक्तिः स्यादतोऽत्युल्बणमारुतान् व्यायामनित्यान् दीप्ताग्नीन् रूक्षांश्च प्रतिवासरम् व्यायामनित्यान् दीप्ताग्नीन् रूक्षांश्च प्रतिवासरम् यथा वा स्नेहभक्तिः स्यादतोऽत्युल्बणमारुतान् व्यायामनित्यान् दीप्ताग्नीन् रूक्षांश्च प्रतिवासरम् यथा वा स्नेहभक्तिः स्यादतोऽत्युल्बणमारुतान् व्यायामनित्यान् दीप्ताग्नीन् रूक्षांश्च प्रतिवासरम् इति स्नेहैस्त्रिचतुरैः इति स्नेहैस्त्रिचतुरैः स्निग्धे स्रोतो विशुद्धये स्निग्धे स्रोतो विशुद्धये निरूहं शोधनं युञ्ज्यात् निरूहं शोधनं युञ्ज्यात् अस्निग्धे स्नेहनं तनोः अस्निग्धे स्नेहनं तनोः इति स्नेहैस्त्रिचतुरैः स्निग्धे स्रोतो विशुद्धये इति स्नेहैस्त्रिचतुरैः स्निग्धे स्रोतो विशुद्धये निरूहं शोधनं युञ्ज्यादस्निग्धे स्नेहनं तनोः निरूहं शोधनं युञ्ज्यादस्निग्धे स्नेहनं तनोः इति स्नेहैस्त्रिचतुरैः स्निग्धे स्रोतो विशुद्धये निरूहं शोधनं युञ्ज्यादस्निग्धे स्नेहनं तनोः इति स्नेहैस्त्रिचतुरैः स्निग्धे स्रोतो विशुद्धये निरूहं शोधनं युञ्ज्यादस्निग्धे स्नेहनं तनोः पञ्चमेऽथ तृतीये वा पञ्चमेऽथ तृतीये वा दिवसे साधके शुभे दिवसे साधके शुभे मध्याह्ने किञ्चिदावृत्ते मध्याह्ने किञ्चिदावृत्ते प्रयुक्ते बलिमङ्गले प्रयुक्ते बलिमङ्गले पञ्चमेऽथ तृतीये वा दिवसे साधके शुभे पञ्चमेऽथ तृतीये वा दिवसे साधके शुभे मध्याह्ने किञ्चिदावृत्ते प्रयुक्ते बलिमङ्गले मध्याह्ने किञ्चिदावृत्ते प्रयुक्ते बलिमङ्गले पञ्चमेऽथ तृतीये वा दिवसे साधके शुभे मध्याह्ने किञ्चिदावृत्ते प्रयुक्ते बलिमङ्गले पञ्चमेऽथ तृतीये वा दिवसे साधके शुभे मध्याह्ने किञ्चिदावृत्ते प्रयुक्ते बलिमङ्गले अभ्यक्तस्वेदितोत्सृष्ट अभ्यक्तस्वेदितोत्सृष्ट मलं नातिबुभुक्षितम् मलं नातिबुभुक्षितम् अवेक्ष्य पुरुषं दोष अवेक्ष्य पुरुषं दोष भेषजादीनि चादरात् भेषजादीनि चादरात् अभ्यक्तस्वेदितोत्सृष्टमलं नातिबुभुक्षितम् अभ्यक्तस्वेदितोत्सृष्टमलं नातिबुभुक्षितम् अवेक्ष्य पुरुषं दोष भेषजादीनि चादरात् अवेक्ष्य पुरुषं दोष भेषजादीनि चादरात् अभ्यक्तस्वेदितोत्सृष्टमलं नातिबुभुक्षितम् अवेक्ष्य पुरुषं दोष भेषजादीनि चादरात् अभ्यक्तस्वेदितोत्सृष्टमलं नातिबुभुक्षितम् अवेक्ष्य पुरुषं दोष भेषजादीनि चादरात् बस्तिं प्रकल्पयेद्वैद्यः बस्तिं प्रकल्पयेद्वैद्यः तद्विद्यैर्बहुभिः सह तद्विद्यैर्बहुभिः सह बस्तिं प्रकल्पयेद्वैद्यस्तद्विद्यैर्बहुभिः सह बस्तिं प्रकल्पयेद्वैद्यस्तद्विद्यैर्बहुभिः सह क्वाथयेद्विंशतिफलम् क्वाथयेद्विंशतिफलम् द्रव्यस्याष्टौ फलानि च द्रव्यस्याष्टौ फलानि च ततः क्वाथात् चतुर्थांशम्
ततः क्वाथा चतुर्थांशम् स्नेहं वाते प्रकल्पयेत् स्नेहं वाते प्रकल्पयेत् क्वाथयेद्विंशतिफलं द्रव्यस्याष्टौ फलानि च क्वाथयेद्विंशतिफलं द्रव्यस्याष्टौ फलानि च ततः क्वाथात् चतुर्थांशं स्नेहं वाते प्रकल्पयेत् ततः क्वाथात् चतुर्थांशं स्नेहं वाते प्रकल्पयेत् क्वाथयेद्विंशतिफलं द्रव्यस्याष्टौ फलानि च ततः क्वाथात् चतुर्थांशं स्नेहं वाते प्रकल्पयेत् क्वाथयेद्विंशतिफलं द्रव्यस्याष्टौ फलानि च ततः क्वाथात् चतुर्थांशं स्नेहं वाते प्रकल्पयेत् पित्ते स्वस्थे च षष्ठांशम् पित्ते स्वस्थे च षष्ठांशम् अष्टमांशं कफेधिके अष्टमांशं कफेधिके सर्वत्र चाष्टमं भागम् सर्वत्र चाष्टमं भागम् कल्काद्भवति वा यथा कल्काद्भवति वा यथा पित्ते स्वस्थे च षष्ठांशमष्टमांशं कफेधिके पित्ते स्वस्थे च षष्ठांशमष्टमांशं कफेधिके सर्वत्र चाष्टमं भागं कल्काद्भवति वा यथा सर्वत्र चाष्टमं भागं कल्काद्भवति वा यथा पित्ते स्वस्थे च षष्ठांशमष्टमांशं कफेधिके सर्वत्र चाष्टमं भागं कल्काद्भवति वा यथा पित्ते स्वस्थे च षष्ठांशमष्टमांशं कफेधिके सर्वत्र चाष्टमं भागं कल्काद्भवति वा यथा नात्यच्छसान्द्रतावस्तेः नात्यच्छसान्द्रतावस्तेः फलमात्रं गुडस्य च फलमात्रं गुडस्य च मधुपट्वादिशेषं च मधुपट्वादिशेषं च युक्त्या सर्वं तदेकतः युक्त्या सर्वं तदेकतः नात्यच्छसान्द्रतावस्तेः फलमात्रं गुडस्य च नात्यच्छसान्द्रतावस्तेः फलमात्रं गुडस्य च मधुपट्वादिशेषं च युक्त्या सर्वं तदेकतः मधुपट्वादिशेषं च युक्त्या सर्वं तदेकतः नात्यच्छसान्द्रतावस्तेः फलमात्रं गुडस्य च मधुपट्वादिशेषं च युक्त्या सर्वं तदेकतः नात्यच्छसान्द्रतावस्तेः फलमात्रं गुडस्य च मधुपट्वादिशेषं च युक्त्या सर्वं तदेकतः उष्णाम्बुकुम्भीबाष्पेण उष्णाम्बुकुम्भीबाष्पेण तप्तं खजसमाहतम् तप्तं खजसमाहतम् उष्णाम्बुकुम्भीबाष्पेण तप्तं खजसमाहतम् उष्णाम्बुकुम्भीबाष्पेण तप्तं खजसमाहतम् प्रक्षिप्य वस्तौ प्रणयेत् प्रक्षिप्य वस्तौ प्रणयेत् पायौ नात्युष्णशीतलम् पायौ नात्युष्णशीतलम् नातिस्निग्धं न वारूक्षं नातिस्निग्धं न वारूक्षं नातितीक्ष्णं न वा मृदु नातितीक्ष्णं न वा मृदु प्रक्षिप्य वस्तौ प्रणयेत् पायौ नात्युष्णशीतलम् प्रक्षिप्य वस्तौ प्रणयेत् पायौ नात्युष्णशीतलम् नातिस्निग्धं न वारूक्षं नातितीक्ष्णं न वा मृदु नातिस्निग्धं न वारूक्षं नातितीक्ष्णं न वा मृदु प्रक्षिप्य वस्तौ प्रणयेत् पायौ नात्युष्णशीतलम् नातिस्निग्धं न वारूक्षं नातितीक्ष्णं न वा मृदु प्रक्षिप्य वस्तौ प्रणयेत् पायौ नात्युष्णशीतलम् नातिस्निग्धं न वारूक्षं नातितीक्ष्णं न वा मृदु नात्यच्छसान्द्रं नो नाति नात्यच्छसान्द्रं नो नाति मात्रं नापटुनाति च मात्रं नापटुनाति च लवणं तद्वदम्लं च लवणं तद्वदम्लं च पठन्त्यन्ये तु तद्विदः पठन्त्यन्ये तु तद्विदः नात्यच्छसान्द्रं नो नाति मात्रं नापटुनाति च
नात्यच्छसान्द्रं नो नातिमात्रं नापटुनाति च लवणं तद्वदम्लं च पठन्त्यन्ये तु तद्विदः लवणं तद्वदम्लं च पठन्त्यन्ये तु तद्विदः नात्यच्छसान्द्रं नो नातिमात्रं नापटुनाति च लवणं तद्वदम्लं च पठन्त्यन्ये तु तद्विदः नात्यच्छसान्द्रं नो नातिमात्रं नापटुनाति च लवणं तद्वदम्लं च पठन्त्यन्ये तु तद्विदः मात्रां त्रिपलिकां कुर्यात् मात्रां त्रिपलिकां कुर्यात् स्नेहमाक्षिकयोः पृथक् स्नेहमाक्षिकयोः पृथक् कर्षार्धं माणिमन्थस्य कर्षार्धं माणिमन्थस्य स्वस्थे कल्कपलद्वयम् स्वस्थे कल्कपलद्वयम् मात्रां त्रिपलिकां कुर्यात् स्नेहमाक्षिकयोः पृथक् मात्रां त्रिपलिकां कुर्यात् स्नेहमाक्षिकयोः पृथक् कर्षार्धं माणिमन्तस्य स्वस्थे कल्कपलद्वयम् कर्षार्धं माणिमन्थस्य स्वस्थे कल्कपलद्वयम् मात्रां त्रिपलिकां कुर्यात् स्नेहमाक्षिकयोः पृथक् कर्षार्धं माणिमन्थस्य स्वस्थे कल्कपलद्वयम् मात्रां त्रिपलिकां कुर्यात् स्नेहमाक्षिकयोः पृथक् कर्षार्धं माणिमन्थस्य स्वस्थे कल्कपलद्वयम् सर्वद्रवाणां शेषाणां फलानि दश कल्पयेत् फलानि दश कल्पयेत् सर्वद्रवाणां शेषाणां फलानि दश कल्पयेत् सर्वद्रवाणां शेषाणां फलानि दश कल्पयेत् माक्षिकं लवणं स्नेहं कल्कं क्वाथमिति क्रमात् आवपेतनिरूहाणाम् एष संयोजने विधिः माक्षिकं लवणं स्नेहं कल्कं क्वाथमिति क्रमात् माक्षिकं लवणं स्नेहं कल्कं क्वाथमिति क्रमात् आवपेतनिरूहाणामेष संयोजने विधिः आवपेतनिरूहाणामेष संयोजने विधिः माक्षिकं लवणं स्नेहं कल्कं क्वाथमिति क्रमात् आवपेतनिरूहाणामेष संयोजने विधिः माक्षिकं लवणं स्नेहं कल्कं क्वाथमिति क्रमात् आवपेतनिरूहाणामेष संयोजने विधिः उत्तानो दत्तमात्रे तु निरूहे तन्मना भवेत् कृतोपधानः सञ्जात वेगश्चोत्कटकसृजेत् उत्तानो दत्तमात्रे तु निरूहे तन्मना भवेत् कृतोपधानः सञ्जात वेगश्चोत्कटकसृजेत् उत्तानो दत्तमात्रे तु निरूहे तन्मना भवेत् कृतोपधानः सञ्जात वेगश्चोत्कटकसृजेत् उत्तानो दत्तमात्रे तु निरूहे तन्मना भवेत् कृतोपधानः सञ्जात वेगश्चोत्कटकसृजेत् आगतौ परमः कालः मुहूर्तो मृत्यवे परम् तत्रानुलोमिकं स्नेह क्षारमूत्राम्लकल्पितम् आगतौ परमः कालो मुहूर्तो मृत्यवे परम् तत्रानुलोमिकं स्नेह क्षारमूत्राम्लकल्पितम् आगतौ परमः कालो मुहूर्तो मृत्यवे परम्
तत्रानुलोमिकं स्नेहक्षारमूत्राम्लकल्पितम् आगतौ परमः कालो मुहूर्तो मृत्यवे परम् तत्रानुलोमिकं स्नेहक्षारमूत्राम्लकल्पितम् त्वरितं स्निग्धतीक्ष्णोष्णं बस्तिमन्यं प्रपीडयेत् विदद्यात् फलवर्तिं वा स्वेदनोत्रासनादि च त्वरितं स्निग्धतीक्ष्णोष्णं बस्तिमन्यं प्रपीडयेत् विदद्यात् फलवर्तिं वा स्वेदनोत्रासनादि च त्वरितं स्निग्धतीक्ष्णोष्णं बस्तिमन्यं प्रपीडयेत् विदद्यात् फलवर्तिं वा स्वेदनोत्रासनादि च त्वरितं स्निग्धतीक्ष्णोष्णं बस्तिमन्यं प्रपीडयेत् विदद्यात् फलवर्तिं वा स्वेदनोत्रासनादि च स्वयमेव निवृत्ते तु द्वितीयोपस्तिरिष्यते तृतीयोऽपि चतुर्थोऽपि यावद्वा सुनिरूढता स्वयमेव निवृत्ते तु द्वितीयोऽपस्तिरिष्यते तृतीयोऽपि चतुर्थोऽपि यावद्वा सुनिरूढता स्वयमेव निवृत्ते तु द्वितीयोऽपस्तिरिष्यते तृतीयोऽपि चतुर्थोऽपि यावद्वा सुनिरूढता स्वयमेव निवृत्ते तु द्वितीयोऽपस्तिरिष्यते तृतीयोऽपि चतुर्थोऽपि यावद्वा सुनिरूढता विरिक्तवच्च योगादीन् विद्याद्योगे तु भोजयेत् कोष्णेन वारिणा स्नातं तनुधन्वरसौदनम् विरिक्तवच्च योगादीन् विद्याद्योगे तु भोजयेत् कोष्णेन वारिणा स्नातं तनुधन्वरसौदनम् विरिक्तवच्च योगादीन् विद्याद्योगे तु भोजयेत् कोष्णेन वारिणा स्नातं तनुधन्वरसौदनम् विरिक्तवच्च योगादीन् विद्याद्योगे तु भोजयेत् कोष्णेन वारिणा स्नातं तनुधन्वरसौदनम् विकाराये निरूढस्य भवन्ति प्रचलैर्मलैः ते सुखोष्णाम्बुसिक्तस्य यान्ति भुक्तवतः शमम् विकाराये निरूढस्य भवन्ति प्रचलैर्मलैः ते सुखोष्णाम्बुसिक्तस्य यान्ति भुक्तवतः शमम् विकाराये निरूढस्य भवन्ति प्रचलैर्मलैः ते सुखोष्णाम्बुसिक्तस्य यान्ति भुक्तवतः शमम् विकाराये निरूढस्य भवन्ति प्रचलैर्मलैः ते सुखोष्णाम्बुसिक्तस्य यान्ति भुक्तवतः शमम् अथवा तार्दितं भूयः सद्य एवानुवासयेत् अथवा तार्दितं भूयः सद्य एवानुवासयेत् सम्यग् हीनाति
सम्यग्हीनाति योगाश्च तस्य स्युस्नेहपीतवत् किञ्चित्कालं स्थितो यश्च स पुरीशो निवर्तते सम्यग्हीनाति योगाश्च तस्य स्युस्नेहपीतवत् किञ्चित्कालं स्थितो यश्च स पुरीशो निवर्तते सम्यग्हीनाति योगाश्च तस्य स्युस्नेहपीतवत् किञ्चित्कालं स्थितो यश्च स पुरीशो निवर्तते सम्यग्हीनाति योगाश्च तस्य स्युस्नेहपीतवत् किञ्चित्कालं स्थितो यश्च स पुरीशो निवर्तते सानुलोमानिलस्नेहः तत्सिद्धमनुवासनम् एकं त्रीन्वा बलासेतु स्नेहबस्तीन् प्रकल्पयेत् सानुलोमानिलस्नेहस्तत्सिद्धमनुवासनम् एकं त्रीन्वा बलासेतु स्नेहबस्तीन् प्रकल्पयेत् सानुलोमानिलस्नेहस्तत्सिद्धमनुवासनम् एकं त्रीन्वा बलासेतु स्नेहबस्तीन् प्रकल्पयेत् सानुलोमानिलस्नेहस्तत्सिद्धमनुवासनम् एकं त्रीन्वा बलासेतु स्नेहबस्तीन् प्रकल्पयेत् पञ्च वा सप्त वा पित्ते नवैकादश वानिले पुनस्ततोऽप्ययुग्मांस्तु पुनरास्थापनं ततः पञ्च वा सप्त वा पित्ते नवैकादश वानिले पुनस्ततोऽप्ययुग्मांस्तु पुनरास्थापनं ततः पञ्च वा सप्त वा पित्ते नवैकादश वानिले पुनस्ततोऽप्ययुग्मांस्तु पुनरास्थापनं ततः पञ्च वा सप्त वा पित्ते नवैकादश वानिले पुनस्ततोऽप्ययुग्मांस्तु पुनरास्थापनं ततः कफपित्तानिलेष्वन्नं यूषक्षीररसैः क्रमात् कफपित्तानिलेष्वन्नं यूषक्षीररसैः क्रमात् वातघ्नौषधनिष्क्वाथ त्रिवृतासैन्धवैर्युतः बस्तिरेकोनिले स्निग्धः स्वाद्वं लोष्णोरसान्वितः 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 न्यग्रोधादिगणक्वाथ पद्मकादिसितायुतौ पित्ते स्वादुहिमौ साद्य
पित्ते स्वादुहिमौ साज्य क्षीरेक्षुरसमाक्षिकौ क्षीरेक्षुरसमाक्षिकौ न्यग्रोधादिगणक्वाथ पद्मकादिसितायुतौ न्यग्रोधादिगणक्वाथ पद्मकादिसितायुतौ पित्ते स्वादुहिमौ साज्य क्षीरेक्षुरसमाक्षिकौ पित्ते स्वादुहिमौ साज्य क्षीरेक्षुरसमाक्षिकौ न्यग्रोधादिगणक्वाथ पद्मकादिसितायुतौ पित्ते स्वादुहिमौ साज्य क्षीरेक्षुरसमाक्षिकौ न्यग्रोधादिगणक्वाथ पद्मकादिसितायुतौ पित्ते स्वादुहिमौ साज्य क्षीरेक्षुरसमाक्षिकौ आरग्वधादिनिष्क्वाथ आरग्वधादिनिष्क्वाथ वत्सकादियुतास्त्रयः वत्सकादियुतास्त्रयः रूक्षाः सक्षौद्रगोमूत्राः रूक्षार्सक्षौद्रगोमूत्राः तीक्ष्णोष्णकटुकाः कफे तीक्ष्णोष्णकटुकाः कफे आरग्वधादिनिष्क्वाथ वत्सकादियुतास्त्रयः आरग्वधादिनिष्क्वाथ वत्सकादियुतास्त्रयः रूक्षाः सक्षौद्रगोमूत्रास्तीक्ष्णोष्णकटुकाः कफे रूक्षार्सक्षौद्रगोमूत्रास्तीक्ष्णोष्णकटुकाः कफे आरग्वधादिनिष्क्वाथ वत्सकादियुतास्त्रयः रूक्षाः सक्षौद्रगोमूत्रास्तीक्ष्णोष्णकटुकाः कफे आरग्वधादिनिष्क्वाथ वत्सकादियुतास्त्रयः रूक्षार्सक्षौद्रगोमूत्रास्तीक्ष्णोष्णकटुकाः कफे त्रयस्ते सन्निपातेऽपि त्रयस्ते सन्निपातेऽपि दोषान् घ्नन्ति यतः क्रमात् दोषान् घ्नन्ति यतः क्रमात् त्रयस्ते सन्निपातेऽपि दोषान् घ्नन्ति यतः क्रमात् त्रयस्ते सन्निपातेऽपि दोषान् घ्नन्ति यतः क्रमात् त्रिभ्यः परं वस्तिमतः त्रिभ्यः परं वस्तिमतः नेच्छन्त्यन्ये चिकित्सकाः नेच्छन्त्यन्ये चिकित्सकाः न हि दोषश्चतुर्थोऽस्ति न हि दोषश्चतुर्थोऽस्ति पुनर्दीयेतयं प्रति पुनर्दीयेतयं प्रति त्रिभ्यः परं वस्तिमतो नेच्छन्त्यन्ये चिकित्सकाः त्रिभ्यः परं वस्तिमतो नेच्छन्त्यन्ये चिकित्सकाः न हि दोषश्चतुर्थोऽस्ति पुनर्दीयेतयं प्रति न हि दोषश्चतुर्थोऽस्ति पुनर्दीयेतयं प्रति त्रिभ्यः परं वस्तिमतो नेच्छन्त्यन्ये चिकित्सकाः न हि दोषश्चतुर्थोऽस्ति पुनर्दीयेतयं प्रति त्रिभ्यः परं वस्तिमतो नेच्छन्त्यन्ये चिकित्सकाः न हि दोषश्चतुर्थोऽस्ति पुनर्दीयेतयं प्रति उत्क्लेशनं शुद्धिकरम् उत्क्लेशनं शुद्धिकरं दोषाणां शमनं क्रमात् दोषाणां शमनं क्रमात् त्रिधैव कल्पयेद्बस्तिम् त्रिधैव कल्पयेद्बस्तिम् इत्यन्येऽपि प्रचक्षते इत्यन्येऽपि प्रचक्षते उत्क्लेशनं शुद्धिकरं दोषाणां शमनं क्रमात् उत्क्लेशनं शुद्धिकरं दोषाणां शमनं क्रमात् त्रिधैव कल्पयेद्बस्तिमित्यन्येऽपि प्रचक्षते त्रिधैव कल्पयेद्बस्तिमित्यन्येऽपि प्रचक्षते उत्क्लेशनं शुद्धिकरं दोषाणां शमनं क्रमात् त्रिधैव कल्पयेद्बस्तिमित्यन्येऽपि प्रचक्षते उत्क्लेशनं शुद्धिकरं दोषाणां शमनं क्रमात् त्रिधैव कल्पयेद्बस्तिमित्यन्येऽपि प्रचक्षते दोषौषधादिबलतः सर्वमेतत् प्रमाणयेत् सम्यङ् निरूढलिङ्गं तु नासम्भाव्य निवर्तयेत् दोषौषधादिबलतः सर्वमेतत् प्रमाणयेत्
दोषौषधादिबलतः सर्वमेतत् प्रमाणयेत् सम्यङ् निरूढलिङ्गं तु नासम्भाव्य निवर्तयेत् सम्यङ् निरूढलिङ्गं तु नासम्भाव्य निवर्तयेत् दोषौषधादिबलतः सर्वमेतत् प्रमाणयेत् सम्यङ् निरूढलिङ्गं तु नासम्भाव्य निवर्तयेत् दोषौषधादिबलतः सर्वमेतत् प्रमाणयेत् सम्यङ् निरूढलिङ्गं तु नासम्भाव्य निवर्तयेत् प्राक्स्नेह एकः पञ्चान्ते प्राक्स्नेह एकः पञ्चान्ते द्वादशास्थापनानि च सान्वासनानि कर्मैवं बस्तयस्त्रिंशदीरिताः प्राक्स्नेह एकः पञ्चान्ते द्वादशास्थापनानि च प्राक्स्नेह एकः पञ्चान्ते द्वादशास्थापनानि च सान्वासनानि कर्मैवं बस्तयस्त्रिंशदीरिताः प्राक्स्नेह एकः पञ्चान्ते द्वादशास्थापनानि च सान्वासनानि कर्मैवं बस्तयस्त्रिंशदीरिताः प्राक्स्नेह एकः पञ्चान्ते द्वादशास्थापनानि च सान्वासनानि कर्मैवं बस्तयस्त्रिंशदीरिताः कालः पञ्चदशैकोऽत्र प्राक्स्नेहोऽन्ते त्रयस्तथा षट्पञ्चवस्त्यन्तरिताः योगोष्टौ बस्तयोऽत्र तु कालः पञ्चदशैकोऽत्र प्राक्स्नेहोऽन्ते त्रयस्तथा षट्पञ्चवस्त्यन्तरिता योगोष्टौ बस्तयोऽत्र तु कालः पञ्चदशैकोऽत्र प्राक्स्नेहोऽन्ते त्रयस्तथा षट्पञ्चवस्त्यन्तरिता योगोष्टौ बस्तयोऽत्र तु कालः पञ्चदशैकोऽत्र प्राक्स्नेहोऽन्ते त्रयस्तथा षट्पञ्चवस्त्यन्तरिता योगोष्टौ बस्तयोऽत्र तु त्रयोनिरूहा स्नेहाश्च स्नेहावाद्यन्तयोरुभौ त्रयोनिरूहा स्नेहाश्च स्नेहावाद्यन्तयोरुभौ स्नेहबस्तिं निरूहं वा नैकमेवातिशीलयेत् उत्क्लेशाग्निवधौ स्नेहात् निरूहान्मरुतो भयम् स्नेहबस्तिं निरूहं वा नैकमेवातिशीलयेत् उत्क्लेशाग्निवधौ स्नेहान्निरूहान्मरुतो भयम् स्नेहबस्तिं निरूहं वा नैकमेवातिशीलयेत् उत्क्लेशाग्निवधौ स्नेहान्निरूहान्मरुतो भयम् स्नेहबस्तिं निरूहं वा नैकमेवातिशीलयेत् उत्क्लेशाग्निवधौ स्नेहान्निरूहान्मरुतो भयम् तस्मान्निरूढस्नेह्यः स्यात् निरूह्यश्चानुवासितः स्नेहशोधनयुक्त्यैवम् बस्ति कर्म त्रिदोषजित्
तस्मान्निरूढस्नेह्यस्यान्निरूह्यश्चानुवासितः तस्मान्निरूढस्नेह्यस्यान्निरूह्यश्चानुवासितः स्नेहशोधनयुक्त्यैवं वस्ति कर्म त्रिदोषजित् स्नेहशोधनयुक्त्यैवं वस्ति कर्म त्रिदोषजित् तस्मान्निरूढस्नेह्यस्यान्निरूह्यश्चानुवासितः स्नेहशोधनयुक्त्यैवं वस्ति कर्म त्रिदोषजित् तस्मान्निरूढस्नेह्यस्यान्निरूह्यश्चानुवासितः स्नेहशोधनयुक्त्यैवं वस्ति कर्म त्रिदोषजित् ह्रस्वया स्नेहपानस्य ह्रस्वया स्नेहपानस्य मात्रया योजितः समः मात्रया योजितः समः मात्रावस्तिस्मृतस्नेहः मात्रावस्तिस्मृतस्नेहः शीलनीयः सदा च सः शीलनीयः सदा च सः ह्रस्वया स्नेहपानस्य मात्रया योजितः समः ह्रस्वया स्नेहपानस्य मात्रया योजितः समः मात्रावस्तिस्मृतस्नेहः शीलनीयः सदा च सः मात्रावस्तिस्मृतस्नेहः शीलनीयः सदा च सः ह्रस्वया स्नेहपानस्य मात्रया योजितः समः मात्रावस्तिस्मृतस्नेहः शीलनीयः सदा च सः ह्रस्वया स्नेहपानस्य मात्रया योजितः समः मात्रावस्तिस्मृतस्नेहः शीलनीयः सदा च सः बालवृद्धाध्वभारस्त्री बालवृद्धाध्वभारस्त्री व्यायामासक्तचिन्तकैः व्यायामासक्तचिन्तकैः वातभग्नाबलाल्पाग्नि वातभग्नाबलाल्पाग्नि नृपेश्वरसुखात्मभिः नृपेश्वरसुखात्मभिः बालवृद्धाध्वभारस्त्री व्यायामासक्तचिन्तकैः बालवृद्धाध्वभारस्त्री व्यायामासक्तचिन्तकैः वातभग्नाबलाल्पाग्नि नृपेश्वरसुखात्मभिः वातभग्नाबलाल्पाग्नि नृपेश्वरसुखात्मभिः बालवृद्धाध्वभारस्त्री व्यायामासक्तचिन्तकैः वातभग्नाबलाल्पाग्नि नृपेश्वरसुखात्मभिः बालवृद्धाध्वभारस्त्री व्यायामासक्तचिन्तकैः वातभग्नाबलाल्पाग्नि नृपेश्वरसुखात्मभिः दोषघ्नो निष्परिहारः दोषघ्नो निष्परिहारः बल्यसृष्टमलः सुखः बल्यसृष्टमलः सुखः दोषघ्नो निष्परिहारो बल्यसृष्टमलः सुखः दोषघ्नो निष्परिहारो बल्यसृष्टमलः सुखः बस्तौ रोगेषु नारीणां बस्तौ रोगेषु नारीणां योनिगर्भाशयेषु च योनिगर्भाशयेषु च द्वित्रास्थापनशुद्धेभ्यः द्वित्रास्थापनशुद्धेभ्यः विदध्याद्वस्तिमुत्तरम् विदध्याद्वस्तिमुत्तरम् बस्तौ रोगेषु नारीणां योनिगर्भाशयेषु च बस्तौ रोगेषु नारीणां योनिगर्भाशयेषु च द्वित्रास्थापनशुद्धेभ्यो विदध्याद्वस्तिमुत्तरम् द्वित्रास्थापनशुद्धेभ्यो विदध्याद्वस्तिमुत्तरम् बस्तौ रोगेषु नारीणां योनिगर्भाशयेषु च द्वित्रास्थापनशुद्धेभ्यो विदध्याद्वस्तिमुत्तरम् बस्तौ रोगेषु नारीणां योनिगर्भाशयेषु च द्वित्रास्थापनशुद्धेभ्यो विदध्याद्वस्तिमुत्तरम् आतुराङ्गुलमानेन आतुराङ्गुलमानेन तन्नेत्रं द्वादशाङ्गुलम् तन्नेत्रं द्वादशाङ्गुलम् वृत्तं गोपुच्छवन्मूल वृत्तं गोपुच्छवन्मूल मध्ययोः कृतकर्णिकम् मध्ययोः कृतकर्णिकम् आतुराङ्गुलमानेन तन्नेत्रं द्वादशाङ्गुलम् आतुराङ्गुलमानेन तन्नेत्रं द्वादशाङ्गुलम्
वृत्तं गोपुच्छवन्मूलमध्ययोः कृतकर्णिकम् वृत्तं गोपुच्छवन्मूलमध्ययोः कृतकर्णिकम् आतुराङ्गुलमानेन तन्नेत्रं द्वादशाङ्गुलम् वृत्तं गोपुच्छवन्मूलमध्ययोः कृतकर्णिकम् आतुराङ्गुलमानेन तन्नेत्रं द्वादशाङ्गुलम् वृत्तं गोपुच्छवन्मूलमध्ययोः कृतकर्णिकम् सिद्धार्थकप्रवेशाग्रम् सिद्धार्थकप्रवेशाग्रम् श्लक्ष्णं हेमादिसम्भवम् श्लक्ष्णं हेमादिसम्भवम् कुन्दाश्वमारसुमनः कुन्दाश्वमारसुमनः पुष्पवृन्तोपमं दृढम् पुष्पवृन्तोपमं दृढम् सिद्धार्थकप्रवेशाग्रं श्लक्ष्णं हेमादिसम्भवम् सिद्धार्थकप्रवेशाग्रं श्लक्ष्णं हेमादिसम्भवम् कुन्दाश्वमारसुमनः पुष्पवृन्तोपमं दृढम् कुन्दाश्वमारसुमनः पुष्पवृन्तोपमं दृढम् सिद्धार्थकप्रवेशाग्रं श्लक्ष्णं हेमादिसम्भवम् कुन्दाश्वमारसुमनः पुष्पवृन्तोपमं दृढम् सिद्धार्थकप्रवेशाग्रं श्लक्ष्णं हेमादिसम्भवम् कुन्दाश्वमारसुमनः पुष्पवृन्तोपमं दृढम् तस्य बस्तर्मृदुलघुः तस्य वस्तर्मृदुलघुः मात्रा सुप्तिर्विकल्प्यवाक् मात्रा शुक्तिर्विकल्प्य वा अथ स्नाताशितस्यास्य अथ स्नाताशितस्यास्य स्नेहवस्तिविधानतः स्नेहवस्तिविधानतः तस्य बस्तर्मृदुलघुर्मात्रा सुप्तिर्विकल्प्यवाक् तस्य वस्तर्मृदुलघुर्मात्रा शुक्तिर्विकल्प्य वा अथ स्नाताशितस्यास्य स्नेहवस्तिविधानतः अथ स्नाताशितस्यास्य स्नेहवस्तिविधानतः तस्य बस्तर्मृदुलघुर्मात्रा शुक्तिर्विकल्प्यवाक् अथ स्नाताशितस्यास्य स्नेहवस्तिविधानतः तस्य वस्तर्मृदुलघुर्मात्रा शुक्तिर्विकल्प्य वा अथ स्नाताशितस्यास्य स्नेहवस्तिविधानतः रजोसुखोपविष्टस्य रजोसुखोपविष्टस्य पीठे जानुसमे मृदौ पीठे जानुसमे मृदौ हृष्टे मेढे स्थिते चर्जौ हृष्टे मेढे स्थिते चर्जौ शनैः स्रोतो विशुद्धये शनैः स्रोतो विशुद्धये रजोसुखोपविष्टस्य पीठे जानुसमे मृदौ रजोसुखोपविष्टस्य पीठे जानुसमे मृदौ हृष्टे मेढे स्थिते चर्जौ शनैः स्रोतो विशुद्धये हृष्टे मेढे स्थिते चर्जौ शनैः स्रोतो विशुद्धये रजोसुखोपविष्टस्य पीठे जानुसमे मृदौ हृष्टे मेढे स्थिते चर्जौ शनैः स्रोतो विशुद्धये रजोसुखोपविष्टस्य पीठे जानुसमे मृदौ हृष्टे मेढे स्थिते चर्जौ शनैः स्रोतो विशुद्धये सूक्ष्मां शलाकां प्रणयेत् सूक्ष्मां शलाकां प्रणयेत् तया शुद्धेनुसेवनि तया शुद्धेनुसेवनि आमेहनान्तं नेत्रं च आमेहनान्तं नेत्रं च निष्कम्पं गुदवत्ततः निष्कम्पं गुदवत्ततः सूक्ष्मां शलाकां प्रणयेत् तया शुद्धेनुसेवनि सूक्ष्मां शलाकां प्रणयेत् तया शुद्धेनुसेवनि आमेहनान्तं नेत्रं च निष्कम्पं गुदवत्ततः आमेहनान्तं नेत्रं च निष्कम्पं गुदवत्ततः सूक्ष्मां शलाकां प्रणयेत् तया शुद्धेनुसेवनि आमेहनान्तं नेत्रं च निष्कम्पं गुदवत्ततः सूक्ष्मां शलाकां प्रणयेत् तया शुद्धेनुसेवनि
आमेहनान्तं नेत्रं च निष्कम्पं कुदवत्ततः पीडितेऽन्तर्गते स्नेहे पीडितेऽन्तर्गते स्नेहे स्नेहभस्तिक्रमोहितः स्नेहभस्तिक्रमोहितः बस्तीननेन विधिना बस्तीननेन विधिना दद्यात्रींश्चतुरोऽपि वा दद्यात्रींश्चतुरोऽपि वा पीडितेऽन्तर्गते स्नेहे स्नेहभस्तिक्रमोहितः पीडितेऽन्तर्गते स्नेहे स्नेहभस्तिक्रमोहितः बस्तीननेन विधिना दद्यात्रींश्चतुरोऽपि वा बस्तीननेन विधिना दद्यात्रींश्चतुरोऽपि वा पीडितेऽन्तर्गते स्नेहे स्नेहभस्तिक्रमोहितः बस्तीननेन विधिना दद्यात्रींश्चतुरोऽपि वा पीडितेऽन्तर्गते स्नेहे स्नेहभस्तिक्रमोहितः बस्तीननेन विधिना दद्यात्रींश्चतुरोऽपि वा अनुवासनवच्छेषम् सर्वमेवास्य चिन्तयेत् सर्वमेवास्य चिन्तयेत् स्त्रीणामार्तवकाले तु यो निर्गृह्णात्यपावृतेः अनुवासनवच्छेषम् सर्वमेवास्य चिन्तयेत् अनुवासनवच्छेषम् सर्वमेवास्य चिन्तयेत् स्त्रीणामार्तवकाले तु यो निर्गृह्णात्यपावृतेः स्त्रीणामार्तवकाले तु यो निर्गृह्णात्यपावृतेः अनुवासनवच्छेषम् सर्वमेवास्य चिन्तयेत् स्त्रीणामार्तवकाले तु यो निर्गृह्णात्यपावृतेः अनुवासनवच्छेषम् सर्वमेवास्य चिन्तयेत् स्त्रीणामार्तवकाले तु यो निर्गृह्णात्यपावृतेः विदधीत तदा तस्मात् अनृतावपि चात्ययेत् योनिविभ्रंशशूलेषु योनिव्यापद्य सृग्दरे विदधीत तदा तस्मादनृतावपि चात्ययेत् योनिविभ्रंशशूलेषु योनिव्यापद्य सृग्दरे विदधीत तदा तस्मादनृतावपि चात्ययेत् योनिविभ्रंशशूलेषु योनिव्यापद्य सृग्दरे विदधीत तदा तस्मादनृतावपि चात्ययेत् योनिविभ्रंशशूलेषु योनिव्यापद्य सृग्दरे नेत्रं दशाङ्गुलम् मुद्ग प्रवेशं चतुरङ्गुलम् अपत्यमार्गे योज्यं स्यात् द्व्यङ्गुलं मूत्रवर्त्मनि नेत्रं दशाङ्गुलं मुद्ग प्रवेशं चतुरङ्गुलम् अपत्यमार्गे योज्यं स्यात् द्व्यङ्गुलं मूत्रवर्त्मनि नेत्रं दशाङ्गुलं मुद्ग प्रवेशं चतुरङ्गुलम् अपत्यमार्गे योज्यं स्यात् द्व्यङ्गुलं मूत्रवर्त्मनि नेत्रं दशाङ्गुलं मुद्ग प्रवेशं चतुरङ्गुलम् अपत्यमार्गे योज्यं स्यात् द्व्यङ्गुलं मूत्रवर्त्मनि मूत्रकृच्छ्रविकारेषु बालानां त्वेकमङ्गुलम् प्रकुञ्चो मध्यमा मात्रा बालानां शुक्तिरेव तु
मूत्रकृच्छ्रविकारेषु बालानां त्वेकमङ्गुलम् मूत्रकृच्छ्रविकारेषु बालानां त्वेकमङ्गुलम् प्रकुञ्चो मध्यमा मात्रा बालानां शुक्तिरेव तु प्रकुञ्चो मध्यमा मात्रा बालानां शुक्तिरेव तु मूत्रकृच्छ्रविकारेषु बालानां त्वेकमङ्गुलम् प्रकुञ्चो मध्यमा मात्रा बालानां शुक्तिरेव तु मूत्रकृच्छ्रविकारेषु बालानां त्वेकमङ्गुलम् प्रकुञ्चो मध्यमा मात्रा बालानां शुक्तिरेव तु उत्तानायाश्रयानायाः उत्तानायाश्रयानायाः सम्यक् सङ्कोच्यशक्तिनी सम्यक् सङ्कोच्यशक्तिनी ऊर्ध्वजान् वा स्त्रिचतुरान् ऊर्ध्वजान् वा स्त्रिचतुरान् अहोरात्रेण योजयेत् अहोरात्रेण योजयेत् उत्तानायाश्रयानाया सम्यक् सङ्कोच्यशक्तिनी उत्तानायाश्रयानाया सम्यक् सङ्कोच्यशक्तिनी ऊर्ध्वजान् वा स्त्रिचतुरान् अहोरात्रेण योजयेत् ऊर्ध्वजान् वा स्त्रिचतुरान् अहोरात्रेण योजयेत् उत्तानायाश्रयानाया सम्यक् सङ्कोच्यशक्तिनी ऊर्ध्वजान् वा स्त्रिचतुरान् अहोरात्रेण योजयेत् उत्तानायाश्रयानाया सम्यक् सङ्कोच्यशक्तिनी ऊर्ध्वजान् वा स्त्रिचतुरान् अहोरात्रेण योजयेत् बस्तीं स्त्रिरात्रमेवं च बस्तीं स्त्रिरात्रमेवं च स्नेहमात्रां विवर्धयन् स्नेहमात्रां विवर्धयन् त्र्यहमेव च विश्रम्य त्र्यहमेव च विश्रम्य प्रणिदध्यात् पुनस्त्र्यहम् प्रणिदध्यात् पुनस्त्र्यहम् बस्तीं स्त्रिरात्रमेवं च स्नेहमात्रां विवर्धयन् बस्तीं स्त्रिरात्रमेवं च स्नेहमात्रां विवर्धयन् त्र्यहमेव च विश्रम्य प्रणिदध्यात् पुनस्त्र्यहम् त्र्यहमेव च विश्रम्य प्रणिदध्यात् पुनस्त्र्यहम् बस्तीं स्त्रिरात्रमेवं च स्नेहमात्रां विवर्धयन् त्र्यहमेव च विश्रम्य प्रणिदध्यात् पुनस्त्र्यहम् बस्तीं स्त्रिरात्रमेवं च स्नेहमात्रां विवर्धयन् त्र्यहमेव च विश्रम्य प्रणिदध्यात् पुनस्त्र्यहम् पक्षाद्विरेको वमितेत् पक्षाद्विरेको वमिते ततः पक्षान्निरूहणम् ततः पक्षान्निरूहणम् सद्यो निरूढश्चान्वास्यः सद्यो निरूढश्चान्वास्यः सप्तरात्राद्विरेचितः सप्तरात्राद्विरेचितः पक्षाद्विरेको वमिते ततः पक्षान्निरूहणम् पक्षाद्विरेको वमिते ततः पक्षान्निरूहणम् सद्यो निरूढश्चान्वास्यः सप्तरात्राद्विरेचितः सद्यो निरूढश्चान्वास्यः सप्तरात्राद्विरेचितः पक्षाद्विरेको वमिते ततः पक्षान्निरूहणम् सद्यो निरूढश्चान्वास्यः सप्तरात्राद्विरेचितः पक्षाद्विरेको वमिते ततः पक्षान्निरूहणम् सद्यो निरूढश्चान्वास्यः सप्तरात्राद्विरेचितः यथा कुसुम्भादियुतात् यथा कुसुम्भादियुतात् तोयाद्रागं हरेत्पटः तोयाद्रागं हरेत्पटः तथा द्रवीकृताद्देहात् तथा द्रवीकृताद्देहात् वस्तिर्निर्हरते मलान् बस्तिर्निर्हरते मलान् यथा कुसुम्भादियुतात् तोयाद्रागं हरेत्पटः यथा कुसुम्भादियुतात् तोयाद्रागं हरेत्पटः तथा द्रवीकृताद्देहात् बस्तिर्निर्हरते मलान् तथा द्रवीकृताद्देहात् बस्तिर्निर्हरते मलान्
यथा कुसुम्भादियुतात् तोयाद्रागं हरेत्पटः तथा द्रवीकृतात् देहाद् बस्तिर्निर्हरते मलान्। यथा कुसुम्भादियुतात् तोयाद्रागं हरेत्पटः तथा द्रवीकृतात् देहाद् बस्तिर्निर्हरते मलान्। शाखागताः कोष्ठगताश्च रोगाः शाखागताः कोष्ठगताश्च रोगाः मर्मोर्ध्व सर्वावयवाङ्गजाश्च मर्मोध्व सर्वावयवाङ्गजाश्च ये सन्ति तेषां न तु कश्चिदन्यः ये सन्ति तेषां न तु कश्चिदन्यः वायोः परं जन्मनि हेतुरस्ति वायोः परं जन्मनि हेतुरस्ति शाखागताः कोष्ठगताश्च रोगा मर्मोर्ध्व सर्वावयवाङ्गजाश्च शाखागताः कोष्ठगताश्च रोगा मर्मोर्ध्व सर्वावयवाङ्गजाश्च ये सन्ति तेषां न तु कश्चिदन्यो वायोः परं जन्मनि हेतुरस्ति ये सन्ति तेषां न तु कश्चिदन्यो वायोः परं जन्मनि हेतुरस्ति शाखागताः कोष्ठगताश्च रोगा मर्मोर्ध्व सर्वावयवाङ्गजाश्च ये सन्ति तेषां न तु कश्चिदन्यो वायोः परं जन्मनि हेतुरस्ति शाखागताः कोष्ठगताश्च रोगा मर्मोर्ध्व सर्वावयवाङ्गजाश्च ये सन्ति तेषां न तु कश्चिदन्यो वायोः परं जन्मनि हेतुरस्ति विश्लेष्मपित्तादिमलोच्चयानां विश्लेष्मपित्तादिमलोच्चयानां विक्षेपसंहारकरस्य यस्मात् विक्षेपसंहारकरस्य यस्मात् तस्यातिवृद्धस्य शमाय नान्यत् तस्यातिवृद्धस्य शमाय नान्यत् बस्तेर्विना भेषजमस्ति किञ्चित् बस्तेर्विना भेषजमस्ति किञ्चित् विश्लेष्मपित्तादिमलोच्चयानां विक्षेपसंहारकरस्य यस्मात् विक्षेष्मपित्तादिमलोच्चयानां विक्षेपसंहारकरस्य यस्मात् तस्यातिवृद्धस्य शमाय नान्यत् बस्तेर्विना भेषजमस्ति किञ्चित् तस्यातिवृद्धस्य शमाय नान्यत् बस्तेर्विना भेषजमस्ति किञ्चित् विश्लेष्मपित्तादिमलोच्चयानां विक्षेपसंहारकरस्य यस्मात् तस्यातिवृद्धस्य शमाय नान्यत् बस्तेर्विना भेषजमस्ति किञ्चित् विश्लेष्मपित्तादिमलोच्चयानां विक्षेपसंहारकरस्य यस्मात् तस्यातिवृद्धस्य शमाय नान्यत् बस्तेर्विना भेषजमस्ति किञ्चित् तस्मात् चिकित्सार्थ इति प्रदिष्टः तस्मात् चिकित्सार्थ इति प्रदिष्टः कृत्स्ना चिकित्सापि च बस्तिरेकैः कृत्स्ना चिकित्सापि च बस्तिरेकैः तथा निजागन्तु विकारकारि तथा निजागन्तु विकारकारि रक्तौषधत्वेन शिराव्यधोऽपि रक्तौषधत्वेन शिराव्यधोऽपि तस्मात् चिकित्सार्थ इति प्रदिष्टः कृत्स्ना चिकित्सापि च बस्तिरेकैः तस्मात् चिकित्सार्थ इति प्रदिष्टः कृत्स्ना चिकित्सापि च बस्तिरेकैः तथा निजागन्तु विकारकारि रक्तौषधत्वेन शिराव्यधोऽपि तथा निजागन्तु विकारकारि रक्तौषधत्वेन शिराव्यधोऽपि तस्मात् चिकित्सार्थ इति प्रदिष्टः कृत्स्ना चिकित्सापि च बस्तिरेकैः तथा निजागन्तु विकारकारि रक्तौषधत्वेन शिराव्यधोऽपि तस्मात् चिकित्सार्थ इति प्रदिष्टः कृत्स्ना चिकित्सापि च बस्तिरेकैः तथा निजागन्तु विकारकारि रक्तौषधत्वेन शिराव्यधोऽपि इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने
बस्तिविधिर्नाम एकोनविंशतितमोऽध्यायः।